ओंकारोबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराण पंचमस्कंध एकादशोऽध्याय। राजा रघुगणंकु भरतंकर उपदेश। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुगमकातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुका। ब्राह्मण उवाच कोविदवादवादान् वदस्य तो नातिविधां वरिष्ठ न सुरयो हि व्यवहारमेनं तत्त्वावमर्शेन सामनन्ति। तथैव राजनुरनुग्रहावेद वितान विद्योर्विजृम्भितेषु न वेदवादेषु हि तत्त्ववादः प्रायेण शुद्धो न च कास्ति साधु। न तस्य तत्त्वग्रहणाय साक्षात् वरीयसीरपि वाचः समासन् स्वप्ने निरुक्त्या गृहमेधि सौख्यं न जस्य हेयानुमितं स्वयं स्यात्। यावन्मनोरजसा पुरुषस्य सत्त्वेन वा तमसा वानुरुद्धं चेतोभिराकृतिभिरातनोति निरङ्कुशं कुशलं चेतरं वा। सवासनात्मा विषयोपरक्तो गुणप्रवाहो विकृतः षोडशात्मा बिभ्रत्पृथङ् नामभिरूपभेदम् अन्तर्बहिष्टं च पुरैस्तनोति। दुःखं सुखं व्यतिरिक्तं च तीव्रं कालोपपन्नं फलमाभिनक्ति। आलिङ्गमायान चितान्तरात्मा स्वदेहिनं संसृतिचक्रकूटः। तावानयं व्यवहार सदाभिः क्षेत्रज्ञसाख्यो भवति स्थूलसूक्ष्मः। तस्मान्मनो लिङ्गमधो वदन्ति
गुणगुणत्वस्य परावरस्य गुणानुरक्तं व्यसनाय जन्तु क्षेमाय नैर्गुण्यमतो मनः स्यात् यथा प्रदीपो घृतवर्तिमस्मन् शिखा सधूमा भजति यनदास्वम् पदं तथा गुणकर्मानुबद्धं वृत्तिर्मनश्रयते नत्र तत्त्वम् गुणानुरक्तं व्यसनाय जन्तोः क्षेमाय नैर्गुण्यमतो मनः स्यात् यथा प्रदीपो घृतवर्तिमस्नन् शिखा सधूमा भजति ह्यन्यदातयम् पदं तथा गुणकर्मानुबद्धं वृत्तिर्मनः श्रयते अन्यत्र तत्त्वम् एकादशासन्मनसो हि वृत्तय आकूतयः पञ्चधियोऽभिमान मात्राणि कर्माणि पुरं च तासां वदन्ति हैकादश वीरभूमि गन्धाकृतिस्पर्श रसस्रवांसि विसर्गरत्यर्त्य भिजळपशिल्पा एकादशं स्वीकरणं ममेति सज्जामहं द्वादश एकबाहु द्रव्यस्वभावाशयकर्मकालै एकादशामी मनसो विकारा सहस्रशः शतशः कोटिशश्च क्षेत्रज्ञतो न मिथुनो स्वतः क्षेत्रज्ञ एता मनसो विभूति जीवस्य मायार्चित्यस्य नित्या आविर्हितः क्वापि तिरोहितश्च शुद्धो विचस्ते यविशुद्धकर्तृः क्षेत्रज्ञ आत्मा पुरुषः पुराणः साक्षात् स्वयं ज्योतिरजः परेश नारायणो भगवान् वासुदेव स्वमाययात्मन्नम् अवधीयमानः यथा नीलसा स्थावरजङ्गमाना आत्मस्वरूपेण निविष्टोऽसत् एवं परो भगवान् वासुदेव क्षेत्रज्ञ आत्मेदमनुप्रविष्टः यथा नीलस्थावरजङ्गमाना आत्मस्वरूपेण निविष्टोऽसत् एवं परो भगवान् वासुदेव क्षेत्रज्ञ आत्मेदमनुप्रविष्टः न जावदेतां तनुभृन्नरेन्द्र विधूयमायां वयुनोदरेण विमुक्तसङ्गो जितषट्सपत्नो वेदात्मतत्त्वं भ्रमति तावत् न जावत्तन्नेनात्मलिङ्गं संसारतापावपनं जनस्य तस्शोकमोह मयरागलोभ वैरानुबन्धं ममतां विधत्ते भ्रातृव्यमेनं तदब्रवीर्यम् उपेक्ष्य याज्ञे धृतम् अप्रमत्तः गुरोर्हरेश्चरणोपासनास्त्रो जहि व्यलीकं स्वयमात्ममोषम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ब्राह्मणोरुगुणसंवादे एकादशोऽध्यायः भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धं अशुद्धं वा मम दोषो न विद्यते श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।